ॐ वासुदेवेन्द्रयोगीन्द्रं नत्वा ज्ञानप्रदं गुरुं मुमुक्षूणां हितार्थाय तत्त्वबोधोऽभिधीयते। साधनचतुष्टयसम्पन्नाधिकारिणां मोक्षसाधनभूतं तत्त्वविवेकप्रकारं वक्ष्यामः। साधनचतुष्टयं किं? नित्यानित्यवस्तुविवेकः, इहामुत्रार्थफलभोगविरागः, शमादिषट्कसम्पत्तिः, मुमुक्षुत्वं चेति। नित्यानित्यवस्तुविवेकः कः? नित्यवस्त्वेकं ब्रह्म, तद्व्यतिरिक्तं सर्वमनित्यम्, अयमेव नित्यानित्यवस्तुविवेकः। विरागः कः? इह स्वर्गभोगेषु इच्छाराहित्यं, शमादिसाधनसम्पत्तिः का? शमोदम उपरमस्तितिक्षा, श्रद्धा समाधानं चेति। शमः कः? मनोनिग्रहः। दमः कः? चक्षुरादिबाह्येन्द्रियनिग्रहः। उपरमः कः? स्वधर्मानुष्ठानमेव। तितिक्षा का? शीतोष्णसुखदुःखादिसहिष्णुत्वम्। श्रद्धा कीदृशी? गुरुवेदान्तवाक्यादिषु विश्वासश्रद्धा। समाधानं किं? चित्तैकाग्रता। मुमुक्षुत्वं किं? मोक्षो मे भूयादिति इच्छा। एतत्साधनचतुष्टयं ततस्तत्त्वविवेकस्याधिकारिणो भवन्ति। तत्त्वविवेकः कः? आत्मा सत्यं तदन्यत् सर्वं मिथ्येति। आत्मा कः? स्थूलसूक्ष्मकारणशरीराद्व्यतिरिक्तः, पञ्चकोशातीतः सन्, अवस्थात्रयसाक्षी, सच्चिदानन्दस्वरूपः सन्, यस्तिष्ठति स आत्मा। स्थूलशरीरं किं? पञ्चीकृतपञ्चमहाभूतैः कृतं, सत्कर्मजन्यं, सुखदुःखादिभोगायतनं शरीरम्। अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यतीति षड्विकारवदेतत् स्थूलशरीरम्। सूक्ष्मशरीरं किं? अपञ्चीकृतपञ्चमहाभूतैः कृतं, सत्कर्मजन्यं, सुखदुःखादिभोगसाधनं। पञ्चज्ञानेन्द्रियाणि, पञ्चकर्मेन्द्रियाणि, पञ्चप्राणादयः, मनश्चैकं, बुद्धिश्चैका, एवं सप्तदशकलाभिः सह यत्तिष्ठति तत् सूक्ष्मशरीरम्। श्रोत्रं त्वक्चक्षुः, रसनाघ्राणमिति पञ्चज्ञानेन्द्रियाणि। श्रोत्रस्य दिग्देवता त्वचो वायुः, चक्षुषः सूर्यः, रसनाया वरुणः, घ्राणस्याश्विनौ इति ज्ञानेन्द्रियदेवताः। श्रोत्रस्य विषयशब्दग्रहणं, त्वचो विषयस्पर्शग्रहणं, चक्षुषो विषयो रूपग्रहणं, रसनाया विषयो रसग्रहणं, घ्राणस्य विषयो गन्धग्रहणमिति। वाक्पाणिपादपायूपस्थानीति पञ्चकर्मेन्द्रियाणि। वाचो देवतावह्निः, हस्तयोरिन्द्रः, पादयोर्विष्णुः,
पायोर्मृत्युः उपस्थस्य प्रजापतिः इति कर्मेन्द्रियदेवताः। वाचो विषयो भाषणं पाण्योर्विषयो वस्तुग्रहणं पादयोर्विषयो गमनं पायोर्विषयो मलत्यागः उपस्थस्य विषय आनन्द इति। कारणशरीरं किम् अनिर्वाच्यानाद्यविद्यारूपं शरीरद्वयस्य कारणमात्रं सत्स्वरूपाज्ञानं निर्विकल्पकरूपं यदस्ति तत्कारणशरीरम्। अवस्थात्रयं किं जाग्रत्स्वप्नसुषुप्त्यवस्थाः। जाग्रदवस्था का श्रोत्रादिज्ञानेन्द्रियैः शब्दादिविषया ज्ञायन्त इति यत् सा जाग्रदवस्था स्थूलशरीराभिमानी आत्मा विश्व इत्युच्यते। स्वप्नावस्था केति चेत् जाग्रदवस्थायां यदृष्टं यच्छ्रुतं तज्जनितवासनया निद्रासमये यः प्रपञ्चः प्रतीयते सा स्वप्नावस्था सूक्ष्मशरीराभिमानी आत्मा तैजस इत्युच्यते। अतः सुषुप्त्यवस्था का अहं किमपि न जानामि सुखेन मया निद्रानुभूयते इति सुषुप्त्यवस्था कारणशरीराभिमानी आत्मा प्राज्ञ इत्युच्यते। पंचकोशाः के अन्नमयः प्राणमयो मनोमयः विज्ञानमय आनन्दमयश्चेति। अन्नमयः कः अन्नरसेनैव भूत्वा अन्नरसेनैव वृद्धिं प्राप्य अन्नरूपपृथिव्यां यद्विलीयते तदन्नमयः कोशः स्थूलशरीरम्। प्राणमयः कः प्राणाद्याः पञ्चवायवः वागादीन्द्रियपञ्चकं प्राणमयः कोशः। मनोमयः कोशः कः मनश्च ज्ञानेन्द्रियपञ्चकं मिलित्वा यो भवति स मनोमयः कोशः। विज्ञानमयः कः बुद्धिज्ञानेन्द्रियपञ्चकं मिलित्वा यो भवति स विज्ञानमयः कोशः। आनन्दमयः कः एवमेव कारणशरीरभूताविद्यास्थमलिनसत्त्वं प्रियादिवृत्तिस्सहितं सत् आनन्दमयः कोशः एतत्कोशपञ्चकम्। मदीयं शरीरं मदीयाः प्राणाः मदीयं मनश्च मदीया बुद्धिः मदीयमज्ञानमिति स्वेनैव ज्ञायते तद्यथा मदीयत्वेन ज्ञातं कटककुण्डलगृहादिकं स्वस्मात् भिन्नं तथा पञ्चकोशादिकं स्वस्मात् भिन्नं मदीयत्वेन ज्ञातम् आत्मा न भवति। आत्मा तर्हि कः सच्चिदानन्दस्वरूपः। सत् किं कालत्रयेऽपि तिष्ठतीति सत् चित् किं ज्ञानस्वरूपः आनन्दः कः सुखस्वरूपः। एवं सच्चिदानन्दस्वरूपं स्वात्मानं विजानीयात्। अथ चतुर्विंशतितत्त्वोत्पत्तिप्रकारं वक्ष्यामः। ब्रह्माश्रया सत्त्वरजस्तमो गुणात्मिका माया अस्ति।
तत आकाशः सम्भूतः आकाशाद्वायुः वायोस्तेजः तेजस आपः अद्भ्यः पृथिवी। एतेषां पञ्चतत्त्वानां मध्ये आकाशस्य सात्विकांशात् श्रोत्रेन्द्रियं सम्भूतं वायोः सात्विकांशात् त्वगिन्द्रियं सम्भूतम् अग्नेः सात्विकांशात् चक्षुरिन्द्रियं सम्भूतं जलस्य सात्विकांशात् रसनेन्द्रियं सम्भूतं पृथिव्याः सात्विकांशात् घ्राणेन्द्रियं सम्भूतम्। एतेषां पञ्चतत्त्वानां समष्टिसात्विकांशात् मनोबुद्ध्यहङ्कारचित्तान्तःकरणानि सम्भूतानि सङ्कल्पविकल्पात्मकं मनः निश्चयात्मिका बुद्धिः अहङ्कर्ता अहङ्कारः चिन्तनकर्तृचित्तम्। मनसो देवता चन्द्रमाः बुद्धेर्ब्रह्मा अहङ्कारस्य रुद्रः चित्तस्य वासुदेवः। एतेषां पञ्चतत्त्वानां मध्ये आकाशस्य राजसांशात् वागीन्द्रियं सम्भूतं वायोराजसांशात् पाणीन्द्रियं सम्भूतं वह्ने राजसांशात् पादेन्द्रियं सम्भूतं जलस्य राजसांशात् उपस्थेन्द्रियं सम्भूतं पृथिव्या राजसांशात् गुदेन्द्रियं सम्भूतम्। एतेषां समष्टिराजसांशात् पञ्चप्राणाः सम्भूताः। एतेषां पञ्चतत्त्वानां तामसांशात् पञ्चीकृतपञ्चतत्त्वानि भवन्ति। पञ्चीकरणं कथमिति चेत् एतेषां पञ्चमहाभूतानां तामसांशस्वरूपम् एकमेकं भूतं द्विधा विभज्य एकमेकमर्धं पृथक् तूष्णीं व्यवस्थाप्य अपरमपरमर्धं चतुर्धा विभज्य स्वाधमन्येषु अर्धेषु स्वभागचतुष्टयसंयोजनं कार्यं तदा पञ्चीकरणं भवति। एतेभ्यः पञ्चीकृतपञ्चमहाभूतेभ्यः स्थूलशरीरं भवति। एवं पिण्डब्रह्माण्डयोरैक्यं सम्भूतम्। स्थूलशरीराभिमानि जीवनामकं ब्रह्मप्रतिबिम्बं भवति। स एव जीवः प्रकृत्या स्वस्मादीश्वरं भिन्नत्वेन जानाति। अविद्योपाधिः सन् आत्मा जीव इत्युच्यते मायोपाधिः सन् ईश्वर इत्युच्यते। एवमुपाधिभेदात् जीवेश्वरभेददृष्टिर्यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं जन्ममरणादिरूपसंसारो न निवर्तते। तस्मात् कारणात् न जीवेश्वरयोः भेदबुद्धिः स्वीकार्या। ननु साहङ्कारस्य किञ्चिद्ज्ञस्य जीवस्य निरहङ्कारस्य सर्वज्ञस्य ईश्वरस्य तत्त्वमसीति महावाक्यात् कथमभेदबुद्धिः स्यात् उभयोर्विरुद्धधर्माक्रान्तत्वात् इति चेत् न। स्थूलसूक्ष्मशरीराभिमानी त्वं पदवाच्यार्थः उपाधिविनिर्मुक्तं समाधिदशासम्पन्नं शुद्धं चैतन्यं त्वं पदलक्ष्यार्थः। एवं सर्वज्ञत्वादिविशिष्ट ईश्वरः तत्पदवाच्यार्थः उपाधिशून्यं शुद्धचैतन्यं तत्पदलक्ष्यार्थः।
एवञ्च जीवेश्वरयोः चैतन्यरूपेण भेदे बाधकाभावः। एवञ्च वेदान्तवाक्यैः सद्गुरूपदेशेन च सर्वेष्वपि भूतेषु येषां ब्रह्मबुद्धिरुत्पन्ना ते जीवन्मुक्ता भवन्ति। ननु जीवन्मुक्तः कः? यथा देहोऽहं पुरुषोऽहं ब्राह्मणोऽहं शूद्रोऽहम् अस्मीति दृढनिश्चयः, तथा नाहं ब्राह्मणो न शूद्रो न पुरुषः, किन्तु असङ्गः सच्चिदानन्दस्वरूपः प्रकाशरूपः सर्वान्तर्यामी चिदाकाशरूपोऽस्मीति दृढनिश्चयरूपापरोक्षज्ञानवान् जीवन्मुक्तः। ब्रह्मैवाहमस्मीत्यपरोक्षज्ञानेन निखिलकर्मबन्धविनिर्मुक्तः स्यात्। कर्माणि कतिविधानि सन्तीति चेत् आगामि सञ्चितप्रारब्धभेदेन त्रिविधानि सन्ति। ज्ञानोत्पत्त्यनन्तरं ज्ञानि देहकृतं पुण्यपापरूपं कर्म यदस्ति तदागामीत्यभिधीयते। सञ्चितं कर्म किम्? अनन्तकोटिजन्मनां बीजभूतं सत् यत्कर्म जातं पूर्वार्जितं तिष्ठति तत्सञ्चितं ज्ञेयम्। प्रारब्धं कर्म किमिति चेत् इदं शरीरमुत्पाद्य इह लोके एवं सुखदुःखादिप्रदं यत्कर्म तत्प्रारब्धं भोगेन नष्टं भवति। प्रारब्धकर्मणां भोगादेव क्षय इति। सञ्चितं कर्म ब्रह्मैवाहमिति निश्चयात्मकज्ञानेन नश्यति। आगामिकर्मापि ज्ञानेन नश्यति। किञ्च आगामिकर्मणां नलिनीदलगतजलवत् ज्ञानिनां सम्बन्धो नास्ति। किञ्च ये ज्ञानिनं स्तुवन्ति भजन्ति अर्चयन्ति तान् प्रति ज्ञानीकृतम् आगामि पुण्यं गच्छति। ये ज्ञानिनं निन्दन्ति द्विषन्ति दुःखप्रदानं कुर्वन्ति तान् प्रति ज्ञानिकृतं सर्वमागामि क्रियमाणं यदवाच्यं कर्म पापात्मकं तद्गच्छति। तथा च आत्मवित् संसारं तीर्त्वा ब्रह्मानन्दम् इहैव प्राप्नोति तरति शोकमात्मवित् इति श्रुतेः। तनुं त्यजतु वा काश्यां स्वपचस्य गृहेऽथवा ज्ञानसम्प्राप्तिसमये मुक्तोऽसौ विगताशयः इति स्मृतेश्च। इति तत्त्वबोधप्रकरणं समाप्तम्। ॐ